शृणुत्वं मुनयः सर्वे गोपालस्य महात्मनः आनन्दस्य प्रमेयस्य नाम द्वादशकं स्तवम् अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधो अस्य श्रीकृष्णद्वादश नाम स्तोत्र महामंद्रस्य फाल्गुण ऋषिः अनुष्टुप् छन्दः श्रीकृष्ण परमात्मा देवता ओम बीजं स्वाहेति शक्तिः श्रीगोपाल कृष्ण प्रीत्यर्थे जपे विनियोगः ध्यानम् जानुभ्यामभिधावन्तम् बाहुभ्यामतिसुन्दरम् सकुण्डलालकं पालम् गोपालं चिन्तये तुषा प्रथमं तु हरिं विद्यां द्वितीयं केशवं तदा तृतीयं पद्मनाभं च चतुर्थं वामनं पञ्चमं वेदगर्भं च षष्ठमं मधुसूदनं सप्तमं वासुदेवं च वराहं षष्ठमं तथा नवमं पुण्डरीकाक्षं दशमं च जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तदा एवं द्वादश नामानि मया प्रोक्तानि फाल्गुण कालत्रयं पडेत्यस्तु तस्य पुण्यफलं शृणु चंद्रायन सहस्रस्य कन्यादाने जतस्य च अश्वमेध सहस्रस्य फलमवाप्नोति मानव अश्वमेध सहस्रस्य फलमवाप्नोति मानव फलमवाप्नोति मानव।